श्रीं क्लीं सर्वपूज्ये देवी मङ्गलचण्डिके। ऐं क्रूं फट् स्वाहेत्येवं चाम्प्येकविंशाक्षरो मनुः। पूज्यकल्पतरुश्चैव भक्तानां सर्वकामदः। दशलक्षजपेनैव मन्त्रसिद्धिर्भवेन्द्रृणाम्। मन्त्रसिद्धिर्भवेद्यस्य स विष्णु सर्वकामदः। ध्यानं च श्रूयतां ब्रह्मन् वेदोक्तं सर्वसम्मतम्। देवीं षोडशवर्षीयां शश्वत्सुस्थिरयौवनां सर्वरूपगुणाढ्यां च कोमलाङ्गीं मनोहराम्। श्वेतचम्पकवर्णाभां चन्द्रकोटिसमप्रभां वह्निशुद्धां शुकाधानां रत्नभूषणभूषिताम्। बिभ्रन्तीं कबरीभारं मल्लिकामाल्यभूषितं बिम्बोष्टिं सुदधीं शुद्धां शरत्पद्मनिभाननाम्। ईषद्धास्य प्रसन्नास्यां सुनीलोत्पन्नलोचनां जगधात्रीं च दात्रीं च सर्वेभ्यः सर्वसम्पदा। संसारसागरे घोरे पीतरूपां वरां भजे। देव्याश्च ध्यानमित्येवं स्तवनं श्रूयतां मुने। प्रयतः सङ्कटग्रस्तो येन तुष्टाव शङ्करः। शङ्कर उवाच रक्ष रक्ष जगन्मातर्देवी मङ्गलचण्डिके। हारिके विपदां राशेर्हर्षमङ्गलकारिके। हर्षमङ्गलदक्षे च हर्षमङ्गलदायिके। शुभे मङ्गलदक्षे च शुभे मङ्गलचण्डिके। मङ्गले मङ्गलार्हे च सर्वमङ्गलमङ्गले। सदा मङ्गलप्रदे देवी सर्वेषां मङ्गलालये। पूज्ये मङ्गलवारे च मङ्गलाभीष्टदैवते। पूज्ये मङ्गलभूपस्य मनुवंशस्य सन्ततम्। मङ्गलाधिष्ठातृदेवी मङ्गलानां च मङ्गले। संसारमङ्गलाधारे मोक्षमङ्गलदायिनी। सारे च मङ्गलाधारे पारे च सर्वकर्मणां। प्रतिमङ्गलवारे च पूजे दुर्गे सुखप्रदे। स्तोत्रेणानेन शम्भुश्च स्तुत्वा मङ्गलचण्डिकां। प्रतिमङ्गलवारे च पूजां कृत्वा गतः शिवः। प्रथमे पूजिता देवी शिवेन सर्वमङ्गला। द्वितीये पूजिता सा च मङ्गलेन ग्रहेण च।
तृतीये पूजिता भद्रा मङ्गलेन गृहेण च चतुर्थे मङ्गले वारे सुन्दरीभिः प्रपूजिता पञ्चमी मङ्गलाकाङ्क्षी नरैर्मङ्गलचण्डिका पूजिता प्रतिविश्वेषु विश्वेशपूजिता सदा ततः सर्वत्र सम्पूज्या बभूव परमेश्वरी देवैश्च मुनिभिश्चैव मानवैर्मनुभिर्मुनेः देव्याश्च मङ्गलस्तोत्रं यः शृणोति समाहितः तन्मङ्गलं भवेत् तस्य न भवेत् तदमङ्गलम् इति मङ्गलाचण्डिकास्तोत्रम् सम्पूर्णम्।